सर्वेभ्यः नमो नमः। प्रिय विद्यार्थिनः, अद्य वयं नीतिशिक्षान्तर्गतं महाकविना भर्तृहरिणा विरचितं नीतिशतकं पठामः। नीतिशतके 99तमं श्लोकम् इदानीं वयं पठामः। उच्चारणं कुर्मः। स्थाल्यां वैदुर्यमय्याम् पचति तिलकणाश्चान्दनैरिन्धनौघैः सौवर्णैर्लाङ्गलाग्रैः विलिखति वसुधामर्कमूलस्य हेतोः कृत्वा कर्पूरखण्डान् वृत्तिमिह कुरुते को द्रवाणां समन्तात् प्राप्ये मां कर्मभूमिं न चरति मनुजो यस्तपो मन्दभाग्ये। पुनः एक बार। स्थाल्यां वैदुर्यमय्यां पचति तिलकणाश्चान्दनैरिन्दनौघैः सौवर्णैर्लाङ्गलाग्रैर्विलिखति वसुधा मर्कमूलस्य हेतोः कृत्वा कर्पूरखण्डान् वृत्तिमिह कुरुते को द्रवाणां समन्तात् प्राप्ये मां कर्मभूमिं न चरति मनुजो यस्तपो मन्दभाग्ये। प्रिय विद्यार्थिनः, एतस्मिन् पद्ये सृग्धरा नामधेयं छन्दः। म्लेभ्नैर्यानां त्रयेण त्रिमुनियतियुता सृग्धरा कीर्तितेयम् इति एतस्य लक्षणमस्ति। इदानीम् एतस्य श्लोकस्य प्रसंगं पश्यामः। प्रस्तुते श्लोके कविः वर्णयति, कवि इत्युक्ते महाकवि भर्तृहरिः, यत् तपोविहीनः जनः मन्दभाग्यः भवति, भाग्यहीनः भवति। एतस्य श्लोकस्य पदच्छेदं कुर्मः। स्थाल्यां सप्तम्यन्तं पदमिदं वैदुर्यमय्यां। स्थाल्यां वैदुर्यमय्यां, वैदुर्यमयी शब्दस्य सप्तम्याम् अस्ति वैदुर्यमय्यां। पचति तिलकणान्, पचति तिलकणान् चान्दनैः, सत्वानुस्वार संधि अस्ति अत्र। चान्दनैः, चान्दनैः इन्धन, चान्दनैः इन्धन ओघैः, अत्र रुत्व संधि अस्ति। इन्धन ओघैः वृद्धि संधि अस्ति अत्र, इन्धन ओघैः। सौवर्णैः लाङ्गलाग्रैः, अत्र रुत्व संधि अस्ति। सौवर्णैः लाङ्गलाग्रैः, लाङ्गल अग्रैः, लाङ्गलाग्रैः दीर्घ संधि अस्ति अत्र। अग्रैः विलिखति, अत्रापि रुत्वमस्ति। वसुधाम् अर्कमूलस्य हेतोः कृत्वा कर्पूरखण्डान्, कर्पूरस्य खण्डाः, कर्पूरखण्डाः तान् कर्पूरखण्डान् वृत्तिमिह कुरुते को द्रवाणां समन्तात् प्राप्य इमां, गुणसन्धि अस्ति अत्र, लेबन्तं पदमस्ति। प्रयाप्य प्राप्य इमां कर्मभूमिं, कर्मणः भूमिं अथवा कर्मणे भूमि तत्पुरुष समास अस्ति अत्र। न चरति मनुजः, यह उत्तम संधि अस्ति अत्र। यस्तपः, यह तपः, तपः मंदभाग्यः, उत्तम संधि। मंदं भाग्यं यस्य सः मंदभाग्यः, बहुव्रीहि समास अस्ति अत्र। इंधनस्य औघै, इंधनौघै, अत्र षष्ठी समासः। लाङ्गलस्य अग्रै, लाङ्गलाग्रैः, अत्रापि षष्ठी। वसुधाम्
अर्कमूलस्य, अर्कस्य मूलः अर्कमूलः, अर्कस्य मूलम् अर्कमूलं, तस्य अर्कमूलस्य षष्ठी समासे अस्ति अत्रापि इति अत्र सामान्यपदानां परिचयः अस्ति। अन्वयं कुर्मः। भवन्तः पश्यन्तु, तृतीयचरणस्य अन्ते अस्ति अन्वयकरणे कर्तृपदम्, और यदि संबोधनम् अस्ति तर्हि सर्वप्रथमं संबोधनं। कर्तृपदं पूर्वं भवति सामान्यतः, क्रियापदम् अन्ते भवति, मध्ये अन्यकारकाणि भवन्ति। अत्र यः मन्दभाग्यः मनुष्यः, यः मन्दभाग्यः मनुष्यः, मनुष्यस्य विशेषणद्वयमस्ति। यः सार्वनामिकं विशेषणं, मन्दभाग्य इति एकं विशेषणं। यः मन्दभाग्यः मनुष्यः मनुजः इमां कर्मभूमिं प्राप्य, इमां प्राप्य, इमां कर्मभूमिं प्राप्य तपः न चरति, तपः न चरति इति एकं चरणं समाप्तम्। सः इह वैदुर्यमय्यां स्थाल्याम्, अत्र पश्यन्तु, वैदुर्यमय्यां स्थाल्यां चान्दनौघैः, चान्दनैः इन्धनौघैः तिलकणान् पचति। अर्कमूलस्य हेतुः सौवर्णैः लाङ्गलाग्रैः वसुधां विलिखति। कर्पूरखण्डान् कृत्वा समन्तात् कोद्रवाणां वृत्तिं कुरुते इति अत्र अन्वयः अस्ति। व्याख्यानं कुर्मः। यः अर्थात् कश्चित् कश्चन पुरुषः, अत्र कश्चन अपि भवितुं शक्नोति, कश्चित् अपि भवितुं शक्नोति। कश्चनः इति विसर्गे नास्ति, अत्र ये लिपिकीय दोषः स्यात्। कश्चन पुरुषः मन्दभाग्यः, मन्दं भाग्यं यस्य सः, अर्थात यस्य भाग्यं मन्दम् अस्ति, भाग्यहीनः, भाग्यरहितः। मनुजः अर्थात मनोः जातः, मनोः संतति, अर्थात मनुष्यः, नरः, मानवः। इमाम अर्थात एताम, कर्म भूमिम, कर्मणः भूमिम, कर्मणः भूमि, ताम कर्म भूमि, कार्यक्षेत्रम, कर्म क्षेत्रम अर्थात संसारम, मर्त्यलोकम। अयम संसारः मनुष्याणां कर्मभूमि अस्ति। मर्त्यलोकं प्राप्य लब्ध्वा, संसारे जन्म लब्ध्वा, तपः अध्यात्म योगम, आत्मज्ञानाय प्रयत्नम, न चरति न करोति न आचरति। अध्यात्म ने योगम न करोति, न चरति न आचरति सह, अर्थात मनुष्य भूमि यह भाग्यहीनः पुरुषः एताम कर्म भूमिं प्राप्य अपि आध्यात्मिकं चिंतनं न करोति, आध्यात्मिकं योगम न करोति, सह इह अर्थात अस्मिन् मर्त्यलोके संसारे वैदुर्यमय्यां, विदुरात् प्रभवति इति वैदुर्यम्। हिंदी भाषायां नीलम, नीलम इति वदन्ति। तस्य विकारः वैदुर्यमयी, तस्यां वैदुर्यमय्याम्, अर्थात वैदुर्यमणि निर्मितायां, चंदनमणि नीलमणि, नीलमणि निर्मितायां स्थाल्यां, स्थाली पात्रे, चांदनैः, चंदन वृक्ष संबंधिभिः, चंदन तरु संबंधिभिः, इंधनौघैः, काष्ठस्य समूहैः, औघै नाम समूह है, इंधनस्य अर्थात काष्ठस्य, औघैः समूहैः, तिलकणान्, तिलस्य कणान्, तिल नाम अन्न कणान् पचति, विक्लेदयति, पचनं करोति।
अर्थात नीलमणि युक्त स्थाली, स्थाली इत्युक्ते पतिली, हिंदी भाषायां वदन्ति चेत् पतिली, डेक्ची, वर्तमान समये कुकर इत्यादिकम् आगतमस्ति। तो नीलमणि युक्त पतिली मध्ये, डेक्ची मध्ये स्थाल्यां तिलान् पचति, तिलकणान् पचति। एकम। द्वितीयम्, अर्कमूलस्य, अर्क नाम मंदारः, हिंदी भाषायां वदन्ति अर्कः, आकड़ा इति वदन्ति सामान्यतः। तस्य अर्कस्य यद मूलम् अस्ति तस्य हेतोः, तस्य प्रयोजनात्, तस्य कारणात् सौवर्णैः, स्वर्णधातु निर्मितैः लाङ्गलाग्रैः हलस्य अग्रभागैः, सीताग्रैः, हलस्य अग्रभागैः वसुधां पृथिवीं धरां विलिखति कर्षति, कर्षणं करोति। किमर्थं हलं चालयति पृथिव्याम्? अर्क प्राप्ति निमित्तम्। आकड़ा मंदार प्राप्त्यर्थम् अर्कस्य मूलस्य कृते। द्वितीयम्। तृतीयम्, कर्पूरखण्डान्, कर्पूरस्य खण्डान् अर्थात घनसारस्य खण्डान्, खण्डः नाम शकलः, तान् शकलान् कृत्वा, कर्पूरस्य खण्डान् कृत्वा विधाय समन्तात् परितः सर्वतः कोद्रवाणां, कोरदूरकाख्यस्य, कोरदूषक नामकस्य विशेषाणां वृत्तिम् आचरणं व्यवहारं कुरुते, करोति। कोरदूषक नामक अन्नम् अस्ति, तस्य कृते आचरणं करोति, एक एक कणान् प्राप्तुं प्रयत्नं करोति इति एतस्य सामान्य व्याख्या अस्ति। अस्य भावार्थं पश्यामः। यः मानवः इमां पृथिवीं, कर्मभूमिम् अथवा कार्यक्षेत्रम् आगत्य सत्कर्मादि रूप तप अनुष्ठानं न आचरति, न करोति, सः भाग्यहीनः जनः कथ्यते। सत्यम्। अर्थात पृथिव्याम् आगत्य अपि यः मानवः जन्म लब्ध्वा अपि सत्कर्माणि न करोति, सः दुर्भाग्यशाली अस्ति। यतोहि सः भाग्यहीनः, हतभाग्यः, हतं भाग्यं यस्य सः हतभाग्यः। वैदूर्य मणि निर्मित पात्रे चंदन काष्ठ समूहै तिलखलिं पचति। अर्थात तिलानाम् एव भोजनं पचति। अर्काख्य मूलस्य, अर्क नामक यह मूलम् अस्ति, तस्य प्राप्त्यर्थं, तस्य कृते सुवर्णमयै हलाग्रैः पृथ्वीं कर्षति। कर्पूरस्य शकलान् कृत्वा चतुर्दिक् कोरदूषणानाम् अन्नानां वेष्टनं करोति। अर्थात सत्कर्म त्यक्त्वा, सत्कर्मणि कालं, सत्कर्म त्यक्त्वा असत्कर्मणि, अनुचित कर्मणि कालं यापयति, सः भाग्यहीनः कथ्यते। प्रिय विद्यार्थिनः, कथनस्य तात्पर्यमिदमस्ति यत् एतत् मानव जन्म सत्कर्माणि कर्तुं प्राप्तं भवति। यह मनुष्यः मानव जन्म लब्ध्वा अपि सत्कर्माणि नाचरति, सः दुर्भाग्यशाली कथितः अस्ति। एतत् कार्यं तथैव अस्ति यथा कश्चन वैदूर्यमणि निर्मिते, नीलमणि निर्मिते पात्रे केवलं तिलानां कृशरां पचति, तिलभोजनं पचति, सामान्य भोजनं पचति। अर्कस्य मूल प्राप्त्यर्थं सुवर्ण निर्मित हलाग्रेण पृथ्वीं कर्षति। प्राप्ति तो किमस्ति? अर्क प्राप्ति, अर्क मूलस्य प्राप्ति। और केन कर्षति? स्वर्ण हलाग्रैः, स्वर्ण निर्मित हलाग्रैः। स्वर्ण निर्मित हलाग्रैः इत्युक्ते मानव जीवनम्।
प्राप्ति कस्य अर्कमूलम अर्थात असत् कर्माणि। अत्र सर्वत्रापि ये तिलखली अस्ति, अत्र तिलखलीं पचति अर्थात व्यर्थमेव, बहु महत्वपूर्णं नास्ति अर्थात अल्प महत्वस्य कार्यम्। अर्कमूल प्राप्ति इत्युक्ते अल्प महत्वस्य कार्यम्। कोरदूषण अन्नानां प्राप्ति अर्थात अल्प महत्वस्य कार्यं करोति। एतत् बहुमूल्यं मानव जीवनं लब्ध्वापि मनुष्यः सत्कर्माणि न करोति, महत्वपूर्णं कार्यं न करोति, सः भाग्यहीनः उक्तः अस्ति महाकविना। व्याकरणं मंदं भाग्यं यस्य सः मंदभाग्यः बहुव्रीहि समासः। मनोः जातः मनुजन डे प्रत्यय अस्ति अत्र। मनौ जातः मनुजः मनोः जातः उपपद समासे अस्ति अत्र। वैदुर्य शब्दात् मयट् प्रत्यय ङीप करणेन टिड्ढाण इति ङीप करणेन वैदुर्यमयी शब्दः भवति दीर्घे ईकारान्तः। तस्य सप्तम्याम् एकवचने रूपं भवति वैदुर्यमय्याम्। सुवर्ण शब्दात् अणकरणेन आदिवृद्धिकरणेन सौवर्णः इति शब्दः भवति। व्री धातोः व्रियवर्णे तेन प्रत्ययेन वृत्ति शब्दः भवति। उपरि तकार एक एव आगते आसीत्, तत्र लिपिकीयः दोषः अस्ति, वृत्तिः एतत् शुद्धम्। वैदुर्ये बालवायजम् इत्यर्थः लवलेश कणालवः इत्यमरः। कोरदूषस्तु कोद्रवः इत्यमरः। मूढात्मा वा अपटुर्निर्भाग्या मंदा इत्यमरः इति पर्यायाः सन्ति। अत्र प्रिय विद्यार्थिनः एतस्मिन् स्रग्धरा नामधेयं यथा अस्माभिः पूर्वम् उक्तं, स्रग्धरा नामधेयं छन्दः, अत्र निदर्शना अलङ्कारः अपि अस्ति। इदानीम् अग्रिमं श्लोकं पठामः। मज्जत्वम्भसि यातु मेरुशिखरं शत्रुञ्जयत्वाहवे वाणिज्यं कृषिसेवने च सकला विद्याकला शिक्षताम्। आकाशं विपुलं प्रयातु खगवत् कृत्वा प्रयत्नं परम्। नाभ्याव्यं भवतीह कर्म वशतो भाव्यस्य नाशः कुतः। पुनरेकवारं बहुगेयं छन्दः शार्दूलविक्रीडितमस्ति यत्र। मज्जत्वम्भसि यातु मेरुशिखरं शत्रुञ्जयत्वाहवे वाणिज्यं कृषिसेवने च सकला विद्याकला शिक्षताम्। आकाशं विपुलं प्रयातु खगवत् कृत्वा प्रयत्नं परम्। नाभाव्यं भवतीह कर्म वशतो भाव्यस्य नाशः कुतः। प्रस्तुते श्लोके कविः वर्णयति, भर्तृहरिः वर्णयति यत् कर्मवशात् भवितव्यता भवत्येव। अर्थात मनुष्याणां यानि कर्माणि पूर्वकृतानि सन्ति अथवा वर्तमाने क्रियन्ते तानि सर्वाणि अपि कर्माणि भवितव्यतां जनयन्ति। अर्थात कर्मवशात् यद् भवितव्यमस्ति तद् भवति एव, अत्र संशयः नास्ति इति यत्र महाकविना भर्तृहरिणा प्रोक्तम्। अत्र पदच्छेदं कुर्मः। मज्जतु अंभसि, मज्जतु अंभसि, अत्र इको यणचि द्वारा उकारस्य वकारः भवति यणसन्धि। यातु लोट्लकारस्य
अंभसि सप्तम्यन्तं पदमस्ति। मज्जतु इति लोट्लकारस्य प्रथम पुरुष एकवचनं, यातु अपि प्रथम पुरुष एकवचनं लोट्लकारस्य। मेरोः शिखरं, मेरोः शिखरं, मेरुशिखरं षष्ठी समासे अस्ति अत्र। शत्रून् जयतु, अत्र अनुस्वार परसवर्ण संधि अस्ति, परसवर्ण भवति अनुस्वारस्य। जयतु आहवे, अत्रापि लोट्लकार है, आहवे यण संधि अपि अस्ति। वाणिज्यं कृषि सेवने, कृषि सेवने, कृषेः सेवने, कृषेः सेवने षष्ठी समासे अस्ति अत्र। सकला विद्याः, कलाः शिक्षतां लोट्लकारस्य पदमिदम्। आकाशं विपुलं प्रयातु खगवत्, कृत्वा त्वान्तं पदं प्रयत्नं परः। न अभाव्यं नाभाव्यं, न अभाव्यं नाभाव्यं, भवितुं शक्यमिति भाव्यं भवति और न भाव्यम अभाव्यम। न अभाव्यम, भवति दीर्घ संधि अस्ति अत्र। भवति इह भवति दीर्घ संधि अस्ति, ह्रस्व ह्रस्व मिलित्वा दीर्घ भवति। कर्म वशतः, कर्मणः वशतः, कर्मणः वशतः, कर्म वशतः। भाव्यस्य नाशः कुतः, गयन्तं पदमस्ति, नश गय नाशः। तसिलन्तं पदमस्ति, किमः कु भूत्वा कुतः। अन्वयं पश्यामः। अत्र अर्थकरणाय मनुष्यः इति अर्थः अत्र प्रगूढः अस्ति, गूढः अस्ति। अंभसि मज्जतु, कोऽपि मनुष्यः अंभसि मज्जतु मेरुशिखरं यातु, आहवे शत्रून् जयतु, आहवे शत्रून् जयतु। वाणिज्यं कृषि सेवने, सकला विद्याः कलाः च शिक्षतां परं प्रयत्नं कृत्वा खगवत् विपुलम् आकाशं प्रयातु। तथापि एतदपि अर्थयोजनाय अपेक्षते। इह कर्मवशतः अभाव्यं न भवति, भाव्यस्य नाशः कुतः भवति। एतस्य व्याख्यानम् इत्थमस्ति। मनुष्य अर्थात कोऽपि मानवः अंभसि, अंभस् उच्यते जलस्य पर्यायत्वेन। अंभस् शब्दस्य सप्तमी एकवचने रूपमस्ति अंभसि अर्थात जले। मज्जतु इत्युक्ते मग्नो भवतु, अर्थात मनुष्यः जले निमग्नो भवतु। पुनः किमस्ति, मेरु शिखरं यातु, सुमेरु पर्वतं गच्छतु। उच्चम अस्ति सुमेरु पर्वतस्य शृंगभागं यातु गच्छतु। आहवे अर्थात संग्रामे, युद्धे। शत्रून् अरीन्, शत्रु शब्दस्य द्वितीय बहुवचनं पदमस्ति। शत्रून् अरीन् जयतु, जयं प्राप्नोतु। वाणिज्यं वणिक्कर्म, वणिजां कर्म। कृषि सेवनम, कृषि कार्ये च। वाणिज्य कर्म पुनः कृषि कार्यम, कृषि कार्यम अथवा सेवन सेवा कार्यम व। सकलाः कलाः, कला सकलाः विद्या, समस्त विद्याः। चतुर्दश विद्याः, वेद पुराण आदि। कलाः चतुष्षष्टि कलाश्च, शिक्षतां प्राप्नोतु, अभ्यस्यतु, अभ्यासं करोतु। परम प्रयत्नं कृत्वा, अत्यधिकं प्रयासं विधाय, खगवत् आकाशवत्, पक्षीवत्, खम गच्छति इति खगः, डय प्रत्यय पुनः उपपद समास है। खम गच्छति इति खगः, खगवत् अर्थात पक्षीवत्। विपुलम विशालम, विस्तृतम।
आकाशम गगनम प्रयातु गच्छतु तथापि पुनरपि इह अत्र मर्त्यलोके अत्र संसारे कर्मवशतः पाप पुण्य पुण्य उचित अनुचित सत असत कर्मानुरोधेन अभाव्यम न भवति, अभावी फलम न भवति, भाव्यस्य नाशः कुतः संभवः, अर्थात तस्य नाशः अपि न भवति, अभावः, भाविनः अभावः नास्ति, अभाविनः भावः नास्ति, नासतो विद्यते भावो ना भावो विद्यते सतः, यद् भवति तद् भवति एव, यस्य अभावः अस्ति तद् न भवति, अर्थात कर्मणः फलं मिलति एव। मनुष्य जले निमग्न भवतु, सुमेरु पर्वतं गच्छतु, युद्धे शत्रून् जयतु, वाणिज्यं करोतु, कृषिं करोतु, सेवा कार्यं करोतु, संपूर्ण विद्या प्राप्नोतु, कला प्राप्नोतु, अत्यन्तं प्रयत्नं कृत्वा पक्षिवत् विस्तृत आकाशे गच्छतु, पुनरपि तथापि एतस्मिन् संसारे कर्मवशीभूतः भूत्वा अभाव्यं न भवति, यत् कर्मणः फलमस्ति तत् प्राप्नोति एव, भाव्यस्य नाशः कुतः संभवः अस्ति, अर्थात भाव्यस्य नाशः न भवति। अस्य भावार्थे अस्ति मनुष्यः जले निमग्नो भवतु, सुमेरु पर्वतस्य शृंगम् आरोहतु, संग्रामे रिपून् पराजितान् करोतु, वाणिज्यम अर्थात कृषि कर्म, सेवा, चतुर्दश विद्याः, चतुष्षष्टि कला च अभ्यस्यतु, उत्कृष्टं प्रयत्नं विधाय पक्षिवत् विस्तृतम् आकाशं गच्छतु, परन्तु पुण्य पुण्य कर्म वशात् यद् भावी फलम् अस्ति तद् न भवति, यत् अभावी फलम् अस्ति तद् न भवति, अर्थात भावी फलमे भवति, अभावी फलं न भवति, भावी फलस्य कदापि नाशोपि भवितुं न शक्नोति, अर्थात यद् भावी तद् भवत्येव, यद् अभावी तद् न भवति, न तदभवेत्, तत् अभवेत्, न भवेत्, तन्न भवेत्। वणिज् शब्दात् से करणेन वाणिज्यं भवति, वणिजः कर्म भावः वा वाणिज्यं भावे कर्मणि अर्थे भवति स्म। कृषि सेवनं, कृषिश्च सेवनं च कृषि सेवनं ते कृषि सेवने इतरेतर द्वन्द्वे अस्ति, कृषिश्च सेवनं च, कृषि सेवने, अभाव्यस्य न भाव्यं भूस्य करणेन भाव्यं भवति, चतुर्दश विद्या अंगानि वेदाश्चत्वारः, चत्वारः वेदाः शिक्षा कल्प विरुक्त व्याकरण छंद ज्योतिंसि इति षडंगानि, मीमांसा शास्त्रम न्याय शास्त्र अधिकम, पुराणम धर्मशास्त्रम, विद्या एताश्चतुर्दश, श्लोके अस्ति से अंगानि वेदाश्चत्वारो मीमांसा न्याय विस्तर, पुराणम धर्मशास्त्रम च विद्या एताश्चतुर्दश, एवं चतुर्दश विद्याः। कोशः मेरुः सुमेरुः हेमाद्रिः त्रयः सन्ति, पर्यायाः शार्दूल विकीर्तन छन्दे अस्ति, अत्र वर्ण साम्यम अस्ति और दीपक अलंकार है, प्रस्तुत प्रस्तुतानां दीपकं भवति, यत्र प्रस्तुतानां पुनः अप्रस्तुतानां, उपमेय पुनः उपमान, द्वयोऽपि उपमानोपमेयो, प्रस्तुतानां अप्रस्तुतानां एक धर्माभि संबंध भवति, सह दीपकः अलंकारः, वर्ण साम्यम यत्र भवति तत्र अनुप्रासः। अग्रिमः श्लोकः को लाभो गुणिसंगम किमसुखं प्राज्येतरैः संगतिः, का हानिः समयच्युतिर्निपुणता, का धर्म तत्त्वे रतिः, कः शूरो विजितेन्द्रियः प्रियतमा,
कानुवृता किं धनम् विद्या किं सुखमप्रवासगमनम् राज्यं किमाज्ञाफलम् को लाभो गुणिसङ्गमः किमसुखम् प्राज्येतरैः सङ्गतिः का हानिः समयच्युतिर्निपुणता का धर्मतत्त्वे रतिः कः शूरो विजितेन्द्रियः प्रियतमा कानुव्रता किं धनम् विद्या किं सुखमस्प्रवासगमनम् राज्यं किमाज्ञाफलम्। शार्दूल विक्रीडितम् अत्र छन्दः अस्ति प्रिय छात्राः। अत्र कविः भर्तृहरिः प्रश्नोत्तरद्वारा जीवनस्य लाभादिकं यद् वास्तविकता अस्ति या तां वास्तविकतां वर्णयति। कः लाभः अस्ति, किम् असुखं, का हानि, का निपुणता, कः शूरः, का अनुव्रता प्रियतमा, किं धनम्, किं सुखं, किं राज्यम्। एतत् सर्वं महाकवि भर्तृहरि प्रश्नोत्तररीत्या वर्णयति। प्रिय विद्यार्थिनः, एतत् नीतिशतकस्य अन्तिमं छन्दः, अन्तिमः श्लोकः। अत्र सारांशरूपेण महाकविना प्रश्नोत्तरमाध्यमेन बहु आकर्षक सुन्दर मनोहर शैल्याम् अनेकेषां प्रश्नानाम् उत्तराणि दत्तानि सन्ति। एतस्य पदच्छेदः अस्ति कः लाभः, उत्तरसन्धिः अस्ति अत्र। लाभः गुणिसङ्गमः, अत्रापि उत्तमम्। गुणिनां सङ्गमः, गुणिसङ्गमः षष्ठीसमासः। किम् असुखं प्राज्य इतरैः, गुणसन्धिः अस्ति अत्र। सङ्गतिः, का हानिः, समयच्युतिः, समयस्य च्युतिः, समयस्य च्युतिः, समयच्युतिः षष्ठीसमासः। च्युतिः निपुणता, च्युतिर्निपुणता रुत्वम्। का धर्मतत्त्वे रतिः, धर्मस्य तत्त्वं धर्मतत्त्वं तस्मिन् धर्मतत्त्वे, अथवा धर्म एव तत्त्वं धर्मतत्त्वं तस्मिन् धर्मतत्त्वे। अत्र उभयमपि भवितुं शक्नोति। धर्मणः धर्मस्य तत्त्वम् अथवा धर्मः एव तत्त्वं, तत्पुरुषसमासः अस्ति। रतिक्तिनरम धातुक्तिनन्तं पदमस्ति रतिः। कः शूरः विजितेन्द्रियः, उत्तरसन्धिः अस्ति। विजितानि इन्द्रियाणि येन सह विजितेन्द्रियः। प्रियतमा तमवन्तं पदमस्ति। का अनुव्रता दीर्घसन्धि, किं धनं विद्या, किं सुखम अप्रवास गमनम, किं राज्यम राज्यम किम आज्ञाफलम, आज्ञायाः फलम आज्ञाफलम इति अत्र सामान्य पदपरिचयः अस्ति। अन्वये पश्यामः। लाभः कः, उत्तरम्। अत्र प्रश्नः अपि अस्ति, उत्तरमपि अस्ति। लाभः कः गुणिसङ्गमः, असुखं किं प्राज्येतरैः सङ्गतिः, हानिः का समयच्युतिः, निपुणता का धर्मतत्त्वे रतिः, शूरः कः विजितेन्द्रियः, प्रियतमा का अनुव्रता, धनं किं विद्या, सुखं किं अप्रवासगमनं, राज्यं किं आज्ञाफलम्। व्याख्यानं कुर्मः। लाभ है अर्थात अभिष्ट प्राप्ति, अभिष्ट लब्धि। लाभ है कः किम नावधेयः, अभिष्ट प्राप्ति किम उच्यते, किमस्ति उच्यते गुणिसङ्गमः। गुणिजनानां सद्गुणयुक्तानां जनानां संपर्कः, सज्जन संगति, गुणिजनानां संगति।
एकस्य प्रश्नसूत्रमस्ति। संसारे लाभः कः अस्ति वास्तविकः लाभः है सज्जनानां संगतिः गुणिजनानां संगतिः। असुखम अर्थात दुःखम किमस्ति संसारे दुःखमस्ति प्राज्येतरैः संगतिः मूर्खजनैः सह। प्राज्य नाम विद्वान इतर नाम भिन्न विद्वद्भ्यः भिन्नाः ये सन्ति ते प्राज्येतराः भवन्ति। प्राज्येतरैः तैः मूर्खैः सह। प्राज्य इतर के सन्ति विद्वद् इतर के सन्ति मूर्खाः। मूर्खैः सह मूढ़ैः सह संगति संगम है। मूर्ख जनानां संगति दुःखम। सद्गुणवतां संगति सुखम। लाभ है लाभ है। हानि का अस्ति क्षति का अस्ति किम नामधेया का इत्युक्ते किम नामधेया उच्यते समयच्युतिः। अर्थात प्रिय विद्यार्थिनः संसारे हानि अस्ति समयच्युति समयस्य पृथक्करणं समय हानि समय त्याग है समय यापनम। भवतां कालः पठनस्य अस्ति इदानीं भवन्तः समयच्युतिं कुर्वन्ति इति हानि अस्ति। अतः हानि न प्राप्तव्य हानि न कर्तव्य समय व्यापनम कालयापनम न करणीयं व्यर्थ समय यापनम समयच्युति इति एव हानि। एकस्य क्षणस्य जीवने सदुपयोगः करणीयः। निपुणता अर्थात निपुणस्य भावः निपुणता दक्षता चतुरता का अस्ति किम नामधेया धर्मतत्त्वे रतिः। धर्मस्य यत् तत्त्वमस्ति धर्मस्य यद् रहस्यमस्ति तस्मिन् धर्मरहस्ये धर्मतत्त्वे रतीनां प्रेम अनुरागः आसक्ति धार्मिक कार्येषु अनुरागः। शूरः कः अस्ति वीरः कः उच्यते किम नामधेयं वीर कर विजितेन्द्रियः। इंद्रियाणाम् उपरि यः जयं प्राप्नोति इंद्रियजयी विजितानि इंद्रियाणि येन सह। बहुव्रीहि समासः अस्ति अत्र। अर्थात इंद्रियाणि सन्ति ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि मनः एतेषाम् उपरि एतेषां विषयाणाम् उपरि यः विजयं प्राप्नोति रूप रस गंध स्पर्श शब्दादिकं यः जयते सः विजितेन्द्रियः जितेन्द्रियः एव वीरः। प्रियतमा का अस्ति अतिशयेन प्रिया का अस्ति अत्यंत प्रिया का करे अनुव्रता आज्ञानुगामिनी स्त्री पत्नी सती स्त्री व्रतम पालयित्री स्त्री। धनम किम अस्ति वित्तम किम उच्यते किम नामधेयं करे विद्या विद्याधनं सर्वधन प्रधानम। चतुर्दश विद्याः अस्माभिः पूर्वश्लोके उक्तं याः चतुर्दश विद्याः सन्ति अंगानि वेदाः सुखं न्यायशास्त्रादिकं धर्मशास्त्रं सर्वं तत्सर्वम् एव वास्तविकं वित्तं धनमस्ति। सुखम किम अस्ति सुखम नाम शर्म श्रीहिंसने सुखने च। श्रीहिंसा धातु और पुनः सुखने अत्र सुख अर्थ अस्ति तो सुखम अर्थात शर्म किम अस्ति शर्म शर्मणि शर्माणि नपुंसकलिंगम शब्दः अस्ति। किम सुखम किम शर्म किम नामधेयम् अर्थात सुखस्य सुखम किम अस्ति अप्रवास गमनम। अर्थात परदेशे यदि गमनम नास्ति अपरदेश अत्र लिखितमस्ति परदेश गमन परदेश गमनस्य अभावः अप्रवास। प्रवास इत्युक्ते परदेश गमनम प्रवासः न परदेश गमनम अप्रवासः। अर्थात स्वदेशे वासः स्वकीय देशे निवासः एव अप्रवासः। राज्यं किमस्ति आधिपत्यं किम् अत्र ए लेखनीयम् अथवा न परदेश गमनं न योजनीयम्। किम राज्यं किमस्ति आधिपत्यं किमस्ति करे आज्ञा फलम आदेशस्य यदि फल प्राप्ति भवति आदेशस्य साफल्यं यदि भवति तदेव आज्ञा फलम भवति। कोऽपि आदेशं पालयति पुत्रादिकं तदेव राज्यम्। अस्तु
अस्य भावार्थं पश्यामः अस्मिन् संसारे सज्जनानां सम्पर्कः एव लाभः अस्ति। मूर्खजनैः सह संगति एव दुःखम्, वृथा कालयापनम् एव हानिः, धर्मरहस्ये अनुरागः एव निपुणता, जितेन्द्रियत्वम् एव वीरत्वम्, पत्यनुकूलचारिणी, पत्युः अनुकूल आचरणकर्त्री या स्त्री सा एव प्रियतमा, विद्या धनम् एव वास्तविकं धनम्, स्वदेश निवासः एव सुखम अर्थात अप्रवास निवास, अप्रतिहत शासनम एव राज्यम, अप्रतिहत अर्थात निर्बाध शासनम एव आज्ञया प्राप्ति भवति, आज्ञया फलं प्राप्तं भवति, आज्ञा पालनं यदि सम्यक् भवति तदेव राज्यम्। एतेषां कार्याणां वास्तविकतायाः अवगमने जीवने साफल्यम् एव लब्धुं शक्यते। व्याकरणम् अस्माभिः यद्यपि पूर्वम् उक्तं चर्चितं, गुणिसंगमः, गुणिनां संगमः, गुणाः सन्ति येषां ते गुणिनः, तेषां गुणिनां संगमः षष्ठी समासे अस्ति। समयस्य च्युतिः षष्ठी समासे, धर्मस्य तत्त्वे अत्रापि षष्ठी, धर्मस्य तत्त्वं तस्मिन् धर्मतत्त्वे। इन्द्रियजै विजितानि इन्द्रियाणि येन सह विजितेन्द्रियः, इन्द्रियाणां जै इन्द्रियजै, अनुव्रता अनुव्रतम यस्याः सा अनुव्रता, आज्ञायाः फलम आज्ञा अथवा आज्ञा एव फलम, आज्ञा फलम, आज्ञायाः फलम इत्यपि। शर्म सात सुखानि च, शर्म सुखस्य पर्यायः सन्ति शर्म सात सातं सुखानि, सुखम शार्दूल विक्रीडितम् अत्र छन्दे अस्ति। एते समस्त नीतिशतकस्य प्रश्नोत्तराणि एतानि सन्ति, एतानि कर्तव्यानि भवद्भिः। अस्तु, वयं पुनः अग्रिम विषयं स्वीकृत्य मिलामः। तावत् सर्वेभ्यः नमो नमः।